दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु वेषणं शं नोऽस्तद्विपदे शं चतुष्पदे ॐ सहस्रशीर्ष पुरुषः सहस्राक्षसहस्रपाद स भूमिं विश्वधो वृत्वा अत्यरिष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यो उदामृतत्वस्येषाणः यदन्नेनातिरोहति ये जावानस्य महिमा अतो जायागश्च पूरुषः पादोऽस्तु विश्वभूतानि त्रिपादस्यामृतमुदे त्रिपादोऽध्वावदेत्पुरुषः पादोऽस्य यः भूत्पुनः ततो विश्वन्विक्रामद शने अभि तस्माद्विराजतायत विराजो अधिपुरुषः सजातोऽत्यरिष्टतः पश्चाद्भूमिमधो पुनः यत्पुरुषं विदधः कतिधा विकल्पयन् यत्पुरुषेण हविषा देवायज्ञमधन्वत वसन्तोऽस्यासि राज्ञो ग्रीष्मैत्मशरद्दविः सप्तास्यासन् परितयः त्रिसप्तसंहितः कृताः देवायज्ञं तन्वानः अवत्नन् पुरुषं पशो तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मादिग्नाः सर्वहुतः संहृतं वसुधाज्यो पशोगं स्तागं चक्रे भायप्याणः आरण्यान्धान्याश्च ये तस्मादिग्नाः सर्वहुतः प्रशस्तामानिदिक्तिरे चन्धागं दिक्तिरे तस्माद् यजो तस्माद्धायिनः तस्मादस्वाजायन्तः ये केचो विधानतः तस्माजादाधावयः यत्पुरुषं विदधः कतिधा विकल्पयन् मुखं किमस्य कौ बाहोर्बाधोरुपाधावुच्यते ब्राह्मणोऽस्य मुखमासेत् बाहोराज्यन्नः कृतः पूर्वदस्य यद्वैश्यः पद्भ्यागं शूद्र अजायत चन्द्रमा मनसो जातः चक्षो सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासिदन्तरिक्षो पद्भ्यां गोविन्दश्रोत्रात् तदा लोकागम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्रजीनः नामानि कृत्याभिभङ्गिदास्ते राधा पुरस्ताजमुधारिहारः शिक्रः प्रविद्धामृतस्ततः तमेवं विद्वानं ह्यपवति नान्यः मन्त्रायण यविद्यते यज्ञेन यज्ञमेधन्त देवाः तान्यर्माणप्रमाण्यासन्न देहनागं महिमानसन्ते यत्र पूर्वे साध्यावन्ति देवाः अभ्यसम्बोधः प्रतिव्रतात् विश्वकर्मणसमवर्ततादि तस्य तस्याविदध्रुवमेते विश्वमाधानवत्ते वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्ताद् तमेवं विद्वानं मृतह्यपवति नान्यः वन्दा विद्युते अयनाय अजा परिश्चरति अग्भे अन्तः अजायमानो बहुधा भिजायते तस्य धीराः परिजानन्ति योनियो मरीचीनां कलमिच्छन्ति वेदसः यो देवेभ्यः आदपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रजाय ब्राह्मणे रुचं ब्राह्मं जनयन्तः देवाग्रदप्रवन्न यस्त्वैमं ब्राह्मणो विश्वाद तस्य देवा सन्वशे तीर्चने लक्ष्मीश वृत्न्यो अहरात्रे पार्श्वे नक्षत्राणि रूपं इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ तत्संध्यावृणीमहे घातुं विघ्नाय घातुं विघ्नपदे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः
ऊर्ध्वं जिघातु वेषिणो शं नो सुद्विपदे शं चतुष्पदे ॐ धाधा पुरस्ताध्यमुधा जहार शक्रः प्रविद्वा मृतस्तदस्रः तमेवं विद्वानमृतिः भवति नान्यः वन्दायनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणं हरे विश्वमेवेदं पुरुषस्तु विश्वमुपजीवते पदिं विश्वस्यात्मे शाश्वतं शिवमच्युतं नारायण महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परब्रह्म नारायणः परः नारायण परो ध्यानं नारायण परः परितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महद सन्ददगं सलादिस्तो लम्भत्या आकोशदन्निवः तस्या आन्तेषुगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महारत्नेर्विश्वासविश्वजामकः स्वक्रमुखे महन्तिष्ठन्नाहारवदः कविर्यज्ञोद्भवदस्तायिरस्मयस्य सुतन्तरः तस्तसन्दावहेति सन्देहः मापादमस्तः तस्य मध्ये अवद्दिशिक अनियार्धव्यवस्थः नीरदयमध्यस्ताल्लेकेव पास्वरः नेहारशोकवत्तन्मे वेदावः आस्वत्यनोपमः तस्या आदिकाय मध्ये परमा